ॐ श्री आञ्जनेयाष्टोत्तरसितनामावली ॐ आञ्जनेयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ सीता ं सीतादेवीमुद्राप्रदायकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ भीमसेनसहायकृते नमः ॐ वरविद्यापरिहाराय नमः ॐ वरशौर्यविनाशकाय नमः ं वरयन्त्रनिराकर्त्रे नमः वों वरमन्त्रप्रभेदकाय नमः वं सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः वों मनोजवाय नमः वों पारिजातद्रुमूलस्थाय नमः ॐ सर्वबन्धविमुक्त्रे नमः ॐ वों रक्षोविद्वंसकारकाय नमः ॐ सर्वयन्त्रात्मकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः ॐ कपिसेनानायकाय नमः ॐ भविष्यचतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ सञ्चलद्वालसन्नद्धलम्बमान शिखोज्वलाय नमः ॐ महाबलपराक्रमाय नमः ं कारागृहविमुक्त्रे नमः ॐ शृङ्खलाबन्धमोचकाय नमः वों सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ लङ्किनीभञ्जनाय नमः ॐ श्रीमते नमः ॐ सर्वमन्त्रस्वरूपिणे नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ गन्धमादनशैलस्ताय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ शूराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ सुराचिताय नमः ॐ महातेजसे नमः ॐ प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ केसरिसुताय नमः ॐ सीताशोकनिवारकाय नमः अञ्जनागर्भसम्भूताय नमः ॐ बालार्कसदृशाननाय नमः ओं विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ओं वज्रकायाय नमः ॐ महाज्युतये नमः ॐ चिरञ्जीविने नमः ॐ रामभक्ताय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ अक्षहन्त्रे नमः ॐ काञ्चनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः ॐ विजितेन्द्रियाय नमः ॐ सिंहिकाप्राणभञ्जनाय नमः ं महारावनमद्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वागधीशाय नमः ओं नवव्याकृतिपण्डिताय नमः ॐ चतुर्बाहवे नमः ॐ दीनबन्धवे नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः रामाचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गलाक्षाय नमः ॐ वामैनाकपूजिताय नमः ॐ कबलीकृतमाताण्डमण्डलाय नमः ॐ दान्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ं शतकण्ठमदावहृते नमः वं योगिने नमः ॐ रामकदालोलाय नमः ॐ सीतान्वेषणपण्डिताय नमः वं वज्रदंष्ट्राय नमः वं वज्रनखाय नमः वों रुद्रवीर्यसमुद्भवाय नमः वों सञ्जीवननगाहत्रे नमः ं सुचये नमः ॐ वाग्मिने नमः ॐ दृढव्रताय नमः ॐ कालनेमिप्रमदनाय नमः ॐ हरिमर्कटमर्कटाय नमः ॐ इन्द्रजित्प्रहितामोघब्रह्मास्त्रनिवारकाय नमः ॐ पादध्वजाग्रसंवासिने नमः ं शरपञ्जरभेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ओं जाम्बवत्प्रीतिवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवाधुरन्धराय नमः